नमस्काराः सुहृदः। अद्य 1,450तमे पाठे सिद्धान्तकौमुद्याः भ्वादिप्रकरणे भवतां सर्वेषां श्रोतृवर्गाणां हार्दिकं स्वागतम् अस्ति। विगते पाठे घस धातुम् आरभ्य हसे हसने इति धातुपर्यन्तं धातूनां रूपाणि निगदितानि। ततः अग्रे अद्य अणिश समाधौ इत्यारभ्य यथाशक्यं केषाञ्चित् धातूनां रूपाणि उच्यन्ते। तत्र अणिश धातुः अणोपदेशः वर्तते। अणोनः इति सूत्रेण उपदेशे यः अणकारः तस्य स्थाने नकारादेशो भवति। अणोपदेशस्य फलम् उपसर्गाद समासेपि अणोपदेशस्य इति सूत्रेण उपसर्गस्थात् निमित्तात् परस्य नस्य अणत्वं भवति। निषधातोः रूपाणि लटि उपधागुणे कृते नेषति, लिटि निनेष निनिषतुः निनिषुः, लुटि नेषिता नेषितारौ नेषितारः, लिटि नेशिष्यति नेशिष्यतः नेशिष्यन्ति, लोटि नेषतु नेषतात् नेषतां नेषन्तु, लङि अनेषत्, विधिलिङि नेषेत्, आशीर्लिङि निष्यात्, लुङि अनेषीत्, लृङि अनेशिष्यत्। तालव्योष्मान्तः, तालव्यः यः ऊष्मा अर्थात तालव्य शकारः, तदन्तः अयं धातुः वर्तते। धातोः अन्त्यः यः शकारः स तालव्यः अस्ति, न मूर्धन्यः न वा दन्त्यः। तालव्योष्मादिः नहीं अत्र न तो अग्रे अग्रे उक्तम्। तालव्योष्मान्तः प्रणेषति, णोपदेशस्य फलं दर्शयति। नेषति इति रूपे प्र इति उपसर्ग योगे उपसर्ग हि यः प्र इति तत्स्थं यत् निमित्तं रेफः तस्मात् परस्य धातोः नकारस्य अणकारादेशो भवति। अतः प्रणेषति इति रूपं भवति। अग्रे धातुस्तः मिष मश शब्दे रोषकृते च, रोषकृतः यः शब्दः तस्मिन् अर्थे रोषे क्रोधे यादृशाः शब्दाः उच्चार्यन्ते कुपितेन जनेन तादृशेषु रूक्षेषु शब्देषु तदर्थे अयम् एतौ धातु प्रयुज्येते। अत्र च इति यः उक्तः तेन च शब्देन उपर्युक्तः अर्थः अपि ग्राह्यः, सः कः समाधिः। अनयोः धातुवोः रोषकृतः शब्दः अपि अर्थः, समाधिः अपि अर्थः, अर्थद्वयं सञ्जातम्। रूपाणि मिषधातोः लटि मेषति, लिटि मिमेष मिमिषतुः मिमिषुः, लुटि मेषिता लिटि मेषिष्यति, लोटि मेषतु लङि अमेषत्, विधिलिङि मेषेत्, आशीर्लिङि मिष्यात्, लुङि अमेषीत्, लृङि अमेशिष्यत्। एवं मश धातोः लटि मशति लिटि ममाश मेषतुः मेषुः एत्वाभ्यास लोपौ भवतः, लुटि मशिता लिटि मशिष्यति, लोटि मशतु लङि अमशत्, विधिलिङि मशेत्, आशीर्लिङि मष्यात्, लुङि अमाशीत् अमशीत्। रूपद्वयम् अतो हलादिर्लघोः इति अकारस्य वृद्धि विकल्पेन लृङि अमशिष्यत्। तालव्योष्मान्तौ एतौ द्वावपि धातु तालव्य शकारान्तौ,
यथा पूर्वः निष धातु तथैव एतौ अपि धातु तालव्य शकारान्तौ वर्तेते। अग्रे अस्ति शव गतौ। गतौ अर्थे शव धातुः वर्तते। अस्माभिस्तु निष्प्राणे देहे अर्थे शवः इति प्रयुज्यते, परन्तु कस्मिंश्चित् देशे अयं धातुः गतौ अर्थे अपि प्रयुज्यते। भाष्ये उक्तं कुत्र प्रयुज्यते। शवतिर् गतिकर्मा कम्बोजेष्वेव भाषितो भवति। कम्बोज देशेषु शव धातुः गतौ क्रियायां प्रयुज्यते। कम्बोज देशः कंबोडिया देशः, यह देशः इदानीं कंबोडिया शब्देन उच्यते। सः देशः कम्बोज देशः। तं देशं गत्वा जानन्तु किं तत्र देशे अद्यापि गतौ अर्थे शव धातुः प्रयुज्यते न वा। तत्र गन्तव्यम् अस्माभिः। विकारे एवैनम् आर्या भाषन्ते। वयम् आर्याः येषाम् आचरणम् आदर्श रूपं भवति ते उच्यन्ते आर्याः। आर्यपदवाच्याः ते भवन्ति। स्वामिनी अर्थे वैश्ये अर्थे च अर्य शब्दः भवति। अर्यः स्वामी वैश्ययोः इति सूत्रेण रडि धातोः यत् प्रत्यये कृते अर्य शब्दः निष्पाद्यते। कस्मिन् अर्थे? स्वामिनी अर्थे, वैश्ये च अर्थे। अनुकरणीया दर्शाचार्य दर्शाचारवतां जनानां कृते आर्य शब्दः प्रयुज्यते। तत्र ण्यत् प्रत्ययो भवति। रडि हलोर् ण्यत् इति सूत्रेण ण्यति कृते रडि धातोः रडिकारस्य वृद्धौ रप्रत्वे आर् आदेशे आर्य शब्दः सिद्ध्यति। यत् प्रत्यये आर्य शब्दः। शब्द धातुः गतौ अर्थे अस्ति। तस्य रूपाणि लटि शवति लिटि शशाव शेवतुः शेवुः हेत्वाभ्यास लोपौ भविष्यतः। लुटि शविता लिटि शविष्यति लोटि शवतु लङि अशवत् विधिलिंगि शवेत् आशीर्लिंगि शव्यात् लुङि अशावीत् अशवीत् वृद्धि विकल्पेन लृङि अशविष्यत्। अत्र उक्तं दन्त्योष्ठ्यान्त दन्त्योष्ठ्यान्तस्तालव्योष्मादिः। शवधातोः आदिः तालव्योष्मा अर्थात तालव्यः शकारः। ऊष्माणस्तु भवन्ति श श सहाः। तेषु तालव्यः अस्ति शः। ईश्वरः इत्यत्र यः शकारः तालव्यः। तालव्यश्चासौ ऊष्मा तालव्योष्मा सः कः तालव्य शकारः। धातोः आदिः वर्तते तालव्योष्मा अन्त्यः वर्तते दन्त्योष्ठ्यः वकारः। वकारस्य दन्तोष्ठं दन्तोष्ठस्थानीयः यः वकारः सः अन्त्यः वर्णः वर्तते। न तु केवलम् ओष्ठ्यः बकारः पवर्गीयः बकारः अन्त्यः नास्ति, अपि तु दन्त्योष्ठ्यः वकारः अन्तः वर्तते। दन्त्योष्ठ्यान्तः अर्थात वकारान्तः तालव्योष्मादिः अर्थात शकारादिः शवति अशवीत् अशावीत् लुङि रूपद्वयम्। अग्रे शश प्लुतगतौ प्लुतेन गमने उत्प्लुत्य यः गच्छति सः भवति शशः।
शशकः। शशति इति शशकः। शशः एव शशकः। पचाद्यचि शशः स एव शशकः। बालः एव बालकः। युवा एव युवकः। वृद्धः एव वृद्धकः। तरुणः एव तरुणकः। वृक्षः एव वृक्षकः। स्वार्थिकः कः प्रत्ययो भवति। तर्हि शश प्लुतगतौ वर्तते अयं तालव्योष्माद्यन्तः। अस्य धातोः आदिः अपि अन्तः अपि तालव्योष्मा अर्थात् षकारः। आदिरपि षकारः अन्त्यः अपि षकारः। आदिश्च अन्तश्च इति आद्यन्तौ। तालव्यश्चासौ ऊष्मा च इति तालव्योष्माणौ। तालव्योष्माणौ आद्यन्तौ यस्य सः तालव्योष्माद्यन्तः। अर्थात यस्य धातोः आदिः अपि तालव्योष्मा अन्तः अपि तालव्योष्मा अर्थात षकारादि षकारान्तः वर्तते। रूपाणि लटि शशति लिटि शशाश शेषतुः शेषुः। एत्वाभ्यास लोपो भवतः। लिटः रूपाणि उक्तानि अपि यत्र शशाश शेषतुः शेषुः शेषिथ थलि च शेटि इति सूत्रेण थलि अपि एत्वाभ्यास लोपो भवतः। लुटि शशिता लिटि शशिष्यति लोटि शशतु लङि अशशत् विधिलिंगि शशेत आशीर्लिंगि शस्यात् लुङि अशाशीत अशाशीत लृङि अशाशिष्यत्। ततः शसु हिंसायाम् अत्र धातौ आदिः तालव्यषकारः अन्त्यः दन्त्यसकारः वर्तते। अतः उक्तं दन्त्योष्मान्तः। दन्त्यश्चासौ ऊष्मा दन्त्योष्मा स अन्तः यस्य स दन्त्योष्मान्तः। दन्त्यसकारः अन्तः यस्य स। पूर्वम् उक्ते धातौ अन्त्यः अपि षकारः तालव्यः। अस्मिन् धातौ अन्त्यः सकारः दन्त्यः आदिः षकारः तालव्यः वर्तते। हिंसायाम् अर्थे अयं धातुरस्ति। अस्य रूपाणि लटि शशति लिटि शशाश शशसतुः शशतुः। अत्र एत्वाभ्यास लोपो न भवतः। किमर्थं न भवतः? प्राप्तौ तु स्तः। अतः एक हल मध्ये नादेशादेर लिटि इति सूत्रेण एत्वाभ्यास लोपौ अत्रापि तथैव प्राप्तौ यथा शश धातौ भवतः। तर्हि अत्र किमर्थं न भवतः? वक्तव्यम् अत्र निषेधोऽस्ति। केन सूत्रेण? न शस दद वादि गुणानां। तत्र अयमेव धातुः प्रथमः उल्लिखितः शस। न शश दद वादि गुणानाम् इति सूत्रेण एत्वाभ्यास लोपयोः निषेधो भवति। अतः लिटि रूपाणि भवन्ति शशास शशसतुः शशसुः शशसिथ शशसथुः शशस शशास शशस शशसिव शशसिम। लुटि शशिता लिटि शशिष्यति लोटि शसतु लङि अशसत् विधिलिंगि शशेत आशीर्लिंगि शस्यात् लुङि अशासीत अशसीत लृङि अशशिष्यत्। अग्रे अस्ति शंसु स्तुतौ। अत्र सकारात् पूर्वम् अनुस्वारः वर्तते। शशु हिंसायाम् इत्यत्र अनुस्वारः नास्ति। अत्र अनुस्वारः अस्ति। सानुस्वारोऽयं धातुः।
स्तुतौ अर्थे वर्तते। अयम दुर्गतौ अपि इति दुर्गः, दुर्गः दुर्गाचार्यः वैयाकरणाचार्यः वदति यत् अयम धातुः स्तुतौ अर्थे अपि अस्ति, सहैव दुर्गतौ अर्थे अपि वर्तते। तत्र कोशकारं प्रमाणयति नृशंसो घातुकः क्रूरः इत्यमरः। नृशंसः नृन् शंसति इति नृशंसः। नृशंसः इति प्रयोगेण ज्ञायते यत् दुर्गाचार्य महोदयेन उक्तः यः अर्थः सः अर्थः अपि प्रामाणिकः एव। शंसति हिनस्ति दुर्गतिं गमयति इति नृशंसः। भवतु रूपाणि लटि शंसति, लिटि शशंस शशंसतुः शशंसुः। अत्र तु यत्वाभ्यास लोपौ प्राप्तौ एव न भवतः। अग्रे शंसिता लुटि शंसिष्यति, लिटि लोटि शंसतु, लङि अशंसत्, विधिलिङि शंसेत्, आशीर्लिङि नकार लोपो भवति। अनिदित् धातुः अस्ति तस्य नकारः वर्तते, अन्त्यात् पूर्वः नकारस्य स्थाने एव अनुस्वारः संजातः। नकारजाव अनुस्वार पंचमौ झलि धातुषु, धातुषु झलि परतः यः अनुस्वारः दृश्यते सः अनुस्वारः नकारजः। उपदेशे नकारः अस्ति, तस्य स्थाने अनुस्वारादेशेन नश्चापदान्तस्य झलि इति सूत्रेण अनुस्वारः भवति। अनुस्वारः यः दृश्यते सः वस्तुतः उपदेशे नकारः अस्ति, अतः तस्य नकारस्य लोपो भवति। आशीर्लिङि यासुटः कित्वात् अनुजितां हलौपधाया किङिति इति सूत्रेण। अतः रूपं लिखितम् आशिषि न लोपः शस्यात्। लुङि अशंसित, लृङि अशंसिष्यत्। अग्रे चः परिकल्कने, कल्कनं शाठ्यं, शाठ्ये अर्थे चः धातुः वर्तते। अस्य रूपाणि क्रमशः लडादिषु लकारेषु चहति, चचाह, चेहतुः चेहुः, चहिता, चहिष्यति, चहतु, अचहत्, चहेत्, चहियात्, अचहीत्। एकमेव रूपम्। अत्र विकल्पेन वृद्धिर् न भवति। कुतः? निषेधात्। केन निषिध्यते? हम्यन्तक्षण स्वस जाग्रणी स्वेतिताम्। अयं धातुः हकारान्तः वर्तते। हकारान्तस्य मकारान्तस्य यकारान्तस्य च धातोः वृद्धिर् न भवति। वृद्धि निषेधात् लुङि अचहीत् इति एकमेव रूपं भवति। लृङि अचहिष्यत्। महा पूजायां, पूजायां सम्माने अर्थे अयं धातुः वर्तते। मह्यते पूज्यते इति महान्। अस्य रूपाणि महति, ममाह, मेहतुः मेहुः, महिता, महिष्यति, महतु, अमहत्, महेत्, महीयात्, अमहीत्। हकारान्तत्वात् वृद्धि निषेधः। अमहिष्यत्। एवमेव रहत्यागे, त्यागे अर्थे रह धातुः, रहति, रराह रेहतुः रेहुः, रहिता, रहिष्यति, रहतु, अरहत्, रहेत्, रहियात्, अरहीत्। हकारान्तत्वात् वृद्धि निषेधः। अरहिष्यत्। रहि गतौ अयं धातुः इदित् वर्तते। इदित्वात् नुमागमो भवति। नकारस्य अनुस्वारे रङ् धातुः भवति। तस्य रूपाणि रंहति, ररंह, रंहिता, रंहिष्यति, रंहतु, अरंहत्, रंहेत्, रंह्यात्। अत्र न लोपो न भवति। यतो हि सूत्रे अनिदिताम् इति उक्तम् अस्ति।
रंग्यात, लुङि अरंहित, लृङि अरंहिष्यत। दृह, द्रिहि, बृह, ब्रीहि, वृद्धौ, वृद्धौ अर्थे एते चत्वारः धातवो वर्तन्ते। तत्र द्वितीय चतुर्थौ धातु इदितौ स्तः, इदित्वात् नुमागमो भवति। एवं च दृङ् बृङ् इति धातु स्वरूपं भवति। क्रमशः रूपाणि द्रिय धातोः, द्रिय धातुः लघुपदः अस्ति, अतः गुण विषये उपधा गुणो भवति। लटि दर्हति, लिटि ददर्ह, दद्रिहतुः दद्रिहुः, लुटि दर्हिता, लिटि दर्हिष्यति, लोटि दर्हतु, लङि अदर्हत्, विधिलिङि दर्हेत्, आशीर्लिङि दृह्यात्, लुङि अदर्हित, दृङि अदर्हिष्यत्। दृङ् धातोः दृङ्हति, ददृङ्ह, दृङ्हिता, दृङ्हिष्यति, दृङ्हतु, अदृङ्हत्, दृङ्हेत्, दृङ्ह्यात्, अदृङ्हित, अदृङ्हिष्यत्। बृहधातोः बर्हति, बबर्ह, बब्रिहतुः, बब्रिहुः, बर्हिता, बर्हिष्यति, बर्हतु, अबर्हत्, बर्हेत्, बृह्यात्, अबर्हित, अबर्हिष्यत्। बृङ्ह धातोः बृङ्हति, बबृङ्ह, बृङ्हिता, बृङ्हिष्यति, बृङ्हतु, अबृङ्हत्, बृङ्हेत्, बृङ्ह्यात्, अबृङ्हीत, अबृङ्हिष्यत्। कानिचित् रूपाणि ग्रन्थे लिखितानि। दर्हति दृह धातोः लटि, ददर्ह दृह धातोः लिटि, दद्रिहतुः द्विवचने, एवं द्रिहि धातोः दृङ्हति, बृह धातोः बर्हति लटि, ब्रीहि धातोः बृंहति लटि। ब्रीहि शब्दे च, ब्रीहि धातुः पूर्वं धातुः उक्तः वृद्धौ अर्थे, किंच अयं धातुः शब्दे अर्थे अपि प्रयुज्यते। कस्मिन् शब्दे? शब्द सामान्ये वा शब्द विशेषे वा? तत्र प्रमाण रूपेण उच्यते बृंहितं करिगर्जितं, करिणः हस्तिनः यत् गर्जितं शब्दनं स शब्दः भवति बृंहितं। हस्तिनः शब्दे बृंहित शब्दः प्रयुज्यते। शब्द विशेषे हस्तिकृत शब्द विशेषे अयं धातुः प्रयुज्यते। ब्रीहिर् इत्येके केचन आचार्याः वदन्ति ब्रीहि इति इदित् धातुः नास्ति, अपितु ब्रीहिर् इति इरित् धातुः अस्ति। तत्र इर् इत्यस्य इर इति संज्ञा वाच्या इति वार्तिकेन समुदायस्य इति संज्ञा भवति। तस्मात् अयं धातुः इदित् न भवति। इदित्वाभावात् नुमागमो न भवति। इरित्वस्य फलं लुङि लकारे भवति। किं फलं भवति? इरितो वा इति सूत्रेण चलेः स्थाने अंगादेश विकल्पः। ब्रीहिर् इत्येके अतएव लुङि अबृहत् अबर्हित् इति रूपद्वयं भवति। चलेः स्थाने अंगादेशे कृते अंगहङ्गित्वात् गुणनिषेधे अबृहत् इति रूपं, पक्षे चलेः सिजादेशे अबर्हित् इति रूपं, रूपद्वयं भवति। किंच यह ब्रीहि धातुः इदित् वर्तते तस्य तु नुमागमे बृंहति इत्यादि निरूपाणि भवन्ति। अयं धातुः इरित् अस्ति, इदित् नास्ति, अतः नुमागमो न भवति। अतः लुङ् लकारं विहाय अन्येषु लकारेषु अस्य धातोः रूपाणि कथं भवन्ति? यथा बृहत् धातोः भवन्ति, बर्हति इत्यादि। बर्ह धातोः यानि रूपाणि तानि एव रूपाणि अस्य इरितः बृहत् धातोः अपि भवन्ति। लुङि विशेषः अस्ति, अस्य रूपद्वयं भवति। बृहत् धातोः तु एकमेव रूपं भवति। तुहिर् दुहिर् उहिर् अर्दने, अर्दने अर्थे एते त्रयः धातवः सन्ति, त्रयोपि इरितः सन्ति। इर इति संज्ञा वाच्या इति वार्तिकेन इर् शब्दस्य इति संज्ञा भवति।
इरित्वस्य फलम् उक्तमेव लुङि लकारे चले स्थाने अंगादेश विकल्पः। रूपाणि तुह धातोः तोहति तुतोह तुतुहतुः तुतुहुः तोहिता तोहिष्यति तोहतु अतोहत् तोहेत् तुहियात् अतोहित अतोहिष्यत्। तथैव दुह धातोः दोहति दुदोह दुदुहतुः दुदुहुः दोहिता दोहिष्यति दोहतु अदोहत् दोहेत दुहियात अदोहित अदोहिष्यत। अयम दुह धातुः अनिट नास्ति अनिट कारिकायां दुह धातु पठितः अस्ति परंतु आचार्याः व्याख्यान्ति यत् अयम धातुः नास्ति अयम धातुः सेट् एव वर्तते इति उक्तं ग्रंथकारेण अत्रैव उक्तम् अनिट कारिकासु अस्य दुहेर ग्रहणं नेच्छन्ति आचार्याः। तत्र व्याख्यानम् एव शरणम् आचार्याणां व्याख्यानम् एव शरणम् व्याख्यान तो विशेष प्रतिपत्तिर नहीं संदेहाद लक्षणम्। दुह धातोः रूपाणि जातानि उह धातोः रूपाणि ओहति लिटि उबोह ऊहतुः ऊहुः उबोहित ऊहतुः ऊह उबोह उहिव उहिम। गुण विषये उकारस्य गुणे कृते अभ्यास्य यः उकारः तस्य उभङ्गादेशो भवति अभ्यासस्य सवर्णे इति सूत्रेण गुणाभाव विषये सवर्ण दीर्घो भवति। अग्रे लुटि ओहिता लिटि ओहिष्यति लोटि ओहतु लङि औहत् आडागमे वृद्धौ विधिलिङि ओहेत आशीर्लिङि उहियात् लुङि इरित्वात् चलेः स्थाने विकल्पेन अंगीकृते यथा तुह धातोः दुह धातोः अतुहत् अतोहित अदुहत् अदोहित तथैव उह धातोः अपि अंगादेश पक्षे औहत् आडागमे कृते सति आटश्च इति वृद्धौ औहत् आडागमा भावे मांगः प्रयोगे मा भवान् उहत् उहत् अत्र चिलेः स्थाने अंग प्रत्यक्षं दृश्यते अंग भावे औहीत आडागमे औहीत लिङि औहिष्यत् एवञ्च एतेषां त्रयाणां धातूनां रूपाणि उक्तानि। उह धातोः रूपाणि ग्रन्थे लिखितानि लटि ओहति उबोह ऊहतुः लिटि लकारे ओहिता लुटि लकारे मा भवान् उहत् लुङि लकारे माङः प्रयोगे आडागमा भावे अंग पक्षे औहीत अंग भावे। अर्ह पूजायां सम्माने अर्थे अर्ह धातुः अस्य रूपाणि अर्हति लिटि आनर्ह अभ्यासे अत आदेः इति अकारस्य दीर्घे तस्मान् नुट् द्विहलः इति नुडागमे आनर्ह अग्रे अर्हिता अर्हिष्यति अर्हतु आर्हत् अर्हेत् अर्ह्यात् आर्हित् आर्हिष्यत् भवतु। अत्र पाठविरामः। ओम शान्ति शान्ति शान्ति।